मध्यप्रदेशे श्री वैद्यनाथेश्वर स्वामी देवता ब्राह्मण हरिहर गुरुचरण संगमस्मिन् वर्तमान व्यवहारिकचान्द्रमणिना स्वस्तिस्त्रय प्रभुवादि षष्ठ्य संवत्सराणां मध्ये शोभकृतनाम संवत्सरे दक्षिणादिने शरदृतौ कार्तीकमासे शुक्लपक्षे सन्नहवस्तु शुक्लपक्षे अद्याः शुक्रपक्षे अद्याः कृष्णपक्षे अद्याः सह कुटुम्बस्य नियुक्त कृष्णपक्षे अद्याः अष्टमी तिथ्यां कालभैरवष्टम्यां वासरः वासवस्तुत्यवासरः शुभवासरे शुभनक्षत्रे शुभलग्ने शुभयोगे शुभकरणे मङ्गलविशेषण विशिष्टागमस्य शुभतिथवैधमानयजमानयस्य गोत्रोद्भवश्च गोत्रोद्भवश्चनं मोहनपूर्ण महालक्ष्मी हारिकानामदक्षिणम् उमामहेश्वरशर्मणः सहधर्ममुक्तिं भरणेनामदस्य शिवमहापरप्रसादपुत्रस्य सुब्रह्मण्य स्वस्वामी देवता वरप्रसाद श्रीमान कार्तिकेय शर्मनामोत्तर मम सहकुटुम्बश्चनं क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्य अष्टैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्य मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं श्री गंगा भवान समेत श्री वैद्यनाथेश्वर स्वामी देवता दृश्य श्री गंगा भवान समेत श्री वैद्यनाथेश्वर स्वामी देवता परिपूर्ण अनुग्रह करुणा कृपा कटाक्ष फलसिद्ध्यर्थं नावश्चक्ति ध्यानमावाहनादि षोडशोपचार पूजां करिष्ये ध्यानम् आपातारणमस्तरान्तं फलं ब्रह्माण्डमा विस्फुरत् ज्योतिष्पाटिकलिङ्गमलिविलसत्पूर्णेन्दुवाङ्कामृते हस्तोकापतमेकपीठमनिशं मुद्रान् वाकां जपेत् यादे ईप्सितसिद्धये द्रुपदं विप्रोपशं चेचिमं ब्रह्माण्डव्याप्तदेह भजदेवरुचा भाषमाना भुजङ्गै कण्ठे कालाकवृद्धा करितशिशिखरा चण्डकोदण्डहस्त त्रक्षारुद्राक्षमाल सुललितवपुषश्याम्भवामूर्तिवेदाः रुद्रश्री रुद्रसूक्त प्रकृतिविभवान् प्रतिष्ठन्तु सौख्यं शञ्च मे भजश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यस्यश्च मे भगश्च मे द्रविडञ्च मे युक्ता च मे दत्ता च मे क्षेमश्च मे नृतिश्च मे विश्वञ्च मे महश्च मे संविच्छ मे ज्ञातञ्च मे सोश्च मे प्रसूश्च मे शीलञ्च मे लयश्च मरुतञ्च मे अमृतञ्च मे क्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भुजञ्च मे सुगञ्च मे शयनञ्च मे शोषाच मे सुगञ्च मे ओम शान्तिः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमणिजपवतोदशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां मुदते नमः यादेषु शिवतमा शिवं बभूवते नरहसिवासर व्यायातमतयानो रुद्रमृडय याते रुद्रसिपातरघोरपापकाशिनि तयानस्तवशन्तमजगिरिशन्ताभिः चाकसीः या विष्णु गिरिशन्तहस्ते विवनिहस्तवे शिवां गिरित्रतां कुरुमाहि पुंसि पुरुषं जगत् शिवेन वचसात्मा गिरिसाक्षावधामसि यथा न सर्वमिज्जगदजग्मघं समना अतदो अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहेगश्च सर्वान् शम्भयन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुणमुदमुभ्रुस्वमङ्गलः एके भागं रुद्राहितो दिक्षश्रुता सहस्रसौ वैशाखं खेडहीमहे असंयो वसत्पतिनीलग्रीवो विलोहितः उदैनं गोपा दृढन्नदहार्य उदैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुसेनधुजे अस्य तत्त्वान् नमस्तेभ्यो शरणं नमः प्रपञ्च धन्वनस्त्वं भयोरात्रिजोर्यां याष्टते हस्तैषवः परात भगवो मम अवदत्वधनस्त्वगं सहस्राक्ष शतेषु देनिशेयसञ्जान मुखासिपोनस्त्वमनो भवनित्यं नरो कवलदिनो विषणियोमानवागं वद अनेशन्नश्चेषव आहुरस्य संगतिः या देहे तन्मेषष्टमहस्ते बभूवते तन्हृदयास्मान् विश्वदस्पमलक्ष्मया परिम्भजनमस्ते अस्त्वायुधाय नातदाय दृष्टमे उभाभ्यां तदे नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् प्रणक्त विश्वतः अदूय इसुदिस्तवारे अस्मिन् विधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवेशे नान्येषाञ्च पतये नमो नमो वृक्षेभ्यो
हरिकेशेभ्यः पशूनां पतये नमो नमस्तस्मिञ्जराय विषीमते पथीनामतये नमो नमो बभृषाय विद्यादिने नानामतये नमो नमो हरिकेशाय भवीदिने पुष्टानामतये नमो नमो भवश्चेति जगतामतये नमो नमो रुद्रायां तथा विने क्षेत्राणां पतये नमो नमः स्तूताय हन्त्याय वनानामतये नमो नमः रोहिताय स्तमतये वृक्षाणामतये नमो नमो मन्त्रिणे वारिजाय कक्षाणामतये नमो नमो भवन्तये वारिविष्टुता यौषधीनामतये नमो नमः उच्छैर्घोषाय आक्रमन्दये देवधीनामतये नमो नमः कृष्णविहिताय धावते सत्त्वानामतये नमो नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः कगभाय विषङ्गिने स्तेनानामतये नमो नमो ऋषिङ्गिन इषुधिमते तस्कराणामतये नमो नमो वञ्चते परिवञ्चते स्थायोनामतये नमो नमो नचेरमे परिचराजारण्यानां पतये नमो नमः स्कृगादिभ्यो जिगागंसभ्यो अष्टदामतये नमो नमो सपद्भ्यो नग्नञ्चलद्भृगुण्डानामतये नमो नमो वस्नेशिने गिरिजराय गुरुञ्चामतये नमो नमो शपद्भ्यो तन्वा विभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमो आयश्चभ्यो विषुषद्भ्यश्च वो नमो नमो सद्भ्यो विद्भ्यश्च वो नमो नमो आशीने विश्वजानेभ्यश्च वो नमो समभ्यो जागरद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो श्वेभ्यो अश्वपतिभ्यश्च वो नमो नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यश्च प्रगम्हतेभ्यश्च वो नमो कृष्टेभ्यो कृष्णपतिभ्यश्च वो नमो भ्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रतिभ्यो रतेभ्यश्च वो नमो रतेभ्यो रतपतिभ्यश्च वो नमो सेनानिभ्यश्च वो नमो क्षत्रुभ्य सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रतकारेभ्यश्च वो नमो कुलालेभ्य कर्मारेभ्यश्च वो नमो पिञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो श्रुभ्यो दर्पगणभ्यश्च वो नमो मृगयोभ्यश्वनिभ्यश्च वो नमो श्वभ्य अश्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च विष्णुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कवर्धिने च वियुक्तकेशाय च नमः सहस्राक्षाय च शरधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीदृष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च मनुषीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः शवे च जिराय च नमः शीघ्रियाय च श्रीविशाय च नमो भूर्म्याय च वस्वन्याय च नमः स्वतस्याय च दीर्घाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च भगवाय च नमो जुगन्याय च बुद्धिजाय च नमः सोभ्याय धृतयाय च नमो याम्याय च क्षेम्याय च नमो पूर्वध्याय च कव्याय च नमः स्मोक्याय च असान्याय च नमो मन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः शुषेनाय च श्रुताय च नमः सूराय च विन्दते च नमो वर्मिने च वरुधिने च नमो बिल्बिने च कवचिने च सुताय च श्रुतसेनाय च नमो दुन्दुभ्य अनस्तः नमो दुन्दुभ्याय च हरण्याय च नमो दृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो ऋषङ्गिने च शुद्धिमते च नमस्तीक्ष्णे च मे च युधने च नमस्त्वायुधाय च सुधन्वने च नमस्तुत्याय च पत्याय च नमः कात्याय च नित्याय च नमस्तुत्याय च सरस्याय च नमो नाज्याय च वैशन्त्याय च नमः कोप्याय च वट्याय च नमो वृष्ट्याय च मनुष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्त्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च हर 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 महादेव नमः सोमाय च रुद्राय च नमस्ताम्राय च ऋणाय च नमः शङ्गाय च वशपतये च नमः उग्राय च भीमाय च नमो अग्रेवताय च दूरेवताय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयश्चराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय च फैन्याय च नमः स्थितत्याय च प्रवाक्याय च नमः हिरण्याय च प्रपद्याय च नमः किगुंसिलाय च क्षयनाय च नमः कवर्धिने च पुनस्तये च नमो गोष्ठ्याय च गुह्याय च नमः तर्क्याय च ज्ञेत्याय च नमः कात्याय च गत्वरेत्याय च नमः प्रदयाय च निवेष्ट्याय च नमः पागं सद्याय च रजस्याय च नमः सृष्ट्याय च हरित्याय च नमो लोक्याय च
अप्याय च नमो भोज्याय च सौम्याय नमो पर्ण्याय च पर्णसत्याय च नमो भगवानाय च विघ्नते च नमः अक्किघते च नमो रक्तलिङ्गेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्मत्येभ्यो नमः अनिर्हतेभ्यो नमः आमेवत्येभ्यः द्रापे उन्दसस्पते दरिद्रन्नीललोहित येषां पुरुषाणामेषां पशूनां मभेर्मानोमो येषां किञ्चन मम तु जाते रुद्रशिवा सनुशिवा विस्वाहवेषजि शिवा रुद्रश्च वेषति तजानो मृडजीवसे इमागुं रुद्राय तमसे वर्धिने क्षयद्वीराय प्रभरामहे यथा नखपशद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुर मृडानो रुद्रो तनो मजश्रुतिक्षेत्वीराय नमसा देवते यच्छं च योच्छमनुराय देवित तदस्त्यामतमरुद्रप्रणेतौ मानो महन्तमुतमानो अद्भकं मानमुक्षन्तमुतमानमुक्षितं मानो वदिप्युतरं मोदमातरं प्रियामानस्तनुको रुद्रदीर्घशः मानस्तोकेतनये मान आयुष्यमानो घोषमानो अश्वेषु नीर्षः वीरान्मानो रुद्रभामितो मदिर्हविष्मन्तो नमसा विदेवते आरात्ते गोघ्नपदपूरुषग्ने क्षयद्वीराय सम्नमस्मेते अस्तु रक्षा च नो अति च देव भ्रूष्यता च नः शर्म यज्जत् द्विबर्हाः स्तुहि स्मृतं कर्तसदं जवानं मृगं न भीममुपहन्तमुग्रं मृडाचरित्रे रुद्रस्तमानो अणियं ते अस्मिन् निवपन्तु सेना परिणो रुद्रश्च हेतलरणक्तवरत्वेषस्य धर्मतदघायो अवस्थिरामघवद्वस्तुनस्वमीढ्वस्तुकाय तनयाय मृडय मीडुष्टम शिवतरु शिवो नः सुमनो भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रताकैः विकीर्तविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयो अण्यमस्मिन् निवपन्तु ताः सहस्राणि सहस्रदा बाहुभोस्तव हेतयः राशामीशानो भगवः पराकीनामुखाकृते सहस्राणि सहस्रसो ये रुद्राधिभूम्यां तेषां सहस्रयोजने अवधन्वानतन्वसि अस्मिन् अञ्चरणवे अन्तरिक्षे प्रवाहति नीलग्रीवासितिकण्ठा शर्व अदक्षमाचर नीलग्रीवासितिकण्ठा इति वगुं रुद्रावपश्रितः ये वृक्षेषु सस्पिञ्जर नीलग्रीवा विलोहित ये भूतानामधिपतयो विशिखाशक्खवर्धिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पदि रक्षय ऐलभृताजच्युतः ये तीर्थानि प्रचरन्ति सुगावन्तो निषिञ्जिनः यदेतावन्तश्च पूजागुंसश्च दिशो रुद्रावतस्थिरे तेषां सहस्रयोजने अवधन्वानि तन्मसि नमो रुद्रेभ्यो बुटुबुटुकोंडि नमो रुद्रेभ्यो ये पृथिव्या ये अंतरिक्षे ये दिवि येषामन्नं भवतो वर्ष मिषमस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशो र्वास्तेभ्यो नमस्ते नो रणजं तुते नमुद्रिस्मो यश्चम्बो द्वेष्टितं भोजभ्ये ददामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृता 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 यो रुद्रोऽग्रव्यो अप्सुयभोषधीशियो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टिः यस्वेषु सुतन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसहाय रुद्रं नमो वृद्धेवमसुरं धमस्य अयं मे अस्तो भगवान् अयं मे भगवत्तरः
अयं मे विश्वभेषजोजगं शिवाभिमर्शनः ये ते सहस्रमयितं पाशामृत्यो मर्त्याय हन्तमे तां यज्ञस्य मायग सर्वानपयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि मम मृत्युर्नश्यत्वायुर्वर्धताम् ॐ शान्ति शान्ति शान्तिः अग्ना विष्णु सजोसते मा वर्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतम् वाजश्च मे प्रशवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे कृतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे प्राणश्च मे पारच मे व्यानश्च मे सुश्च मे चित्तञ्च मे आदीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलं च ममोजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे बलं च मे ज्ञान च मे स्थान च मे परोगुंसि च मे शरीरा च मे ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे वश्च मे अम्बश्च मे जयिमा च मे महिमा च मे बलिमा च मे प्रतिमा च मे परश्मा च मे द्रागुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे तरं च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जरिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुखं च मे सुपदं च मरुद्धं च मरुद्धिश्च मे कृतं च मे कृत्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे भजश्च मे प्रियं च मे रुकामश्च मे कामश्च मे सौभरसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे दमिनं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे दुष्ट मे विस्मं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीलं च मे लयश्च मरुतं च मे अमृतं च मे क्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्वं च मे भजं च मे सुखं च मे शयनं च मे शूषा च मे सुदिनं च मे ॐ शान्ति शान्ति ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति कासेफ आप जिस मौके पर से Imare. आप जी या परलिया भला पट